सर्वेभ्यो नमो नमः। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नगेन्द्रकन्या वृषकेतुनाभ्यां नमो नमः शंकर पार्वतीभ्यां नमो नमः शंकर पार्वतीभ्याम्। अत्र समुपस्थिताः सर्वेपि संस्कृत विद्या समाराधकाः सम्मान्याः। अद्य श्रावण पूर्णिमा संस्कृत दिवसः, अतः सर्वप्रथमं भवद्भ्यः सर्वेभ्यः सर्वाभ्यश्च संस्कृत दिवसस्य हार्दिक्यः शुभकामनाः मंगलकामनाः सन्तु इति। जानन्ति भवन्तः, अस्माकं कश्चिदपि कार्यक्रमः मंगलाचरणेन आरम्भः अन्तः मध्यमश्च इत्युक्ते आद्येपि मध्येपि अन्तेपि अस्माकीना काचित् परम्परा वर्तते। तर्हि आद्यत्वं तु आचराम एव, अतः तदर्थं निवेदयामि परिचयात् प्राक् एव एतदर्थं मंगलाचरणाय श्रीमन्तः डॉक्टर सर्वेश कुमार शाण्डिल्य महोदयाः सन्ति, मंगलाचरणाय निवेद्यन्ते। ध्वनिः श्रूयते? यत्पादपङ्कजरजः परिमार्जितेषु चेतस्सु दर्पणतला मलतां गतेषु शब्दार्थ संपद उदारतरा स्फुरन्ति शब्दार्थ संपद उदारतरा स्फुरन्ति विघ्नच्छिदस्तु भगवान् सगणाधिनाथः विघ्नच्छिदस्तु भगवान् सगणाधिनाथः गंगातरंगरमणीयजटाकलापं गौरी निरंतर विभूषित वामभागम् नारायण प्रियमनंगमदापहारम् नारायण प्रियमनंगमदापहारम् वाराणसीपुरपतिं भज विश्वनाथम् वाराणसीपुरपतिं भज विश्वनाथम्। नमो नमः। नमः सर्वेभ्यः। अयि विद्वांसः सम्मान्याः, जानन्ति भवन्तः स्वातन्त्र्योत्तर अस्माकीनोऽयं व्यवहारः प्रायेण संस्कृतमयः चातुर्वेद संस्कृत प्रचार संस्थान द्वारा स्वतंत्रता दिवसतः आरभ्य यानी 15 दिनांकतः आरभ्य 21 दिनांकं यावत् संस्कृत सप्ताहाचरणाय चिन्तितोऽस्ति। संस्थानद्वारा संस्कृत सप्ताहावसरे विभिन्नाः कार्यक्रमाः परिकल्पिताः सन्ति। तेषु आशु भाषण प्रतियोगितायाः क्रमः अद्य अत्र क्रमवशात् 18 दिनाङ्कः लिखितः अस्ति, वस्तुतः अद्य 19 दिनाङ्कः अस्ति। अद्य आशु भाषण प्रतियोगितायां भवतां सर्वेषां हार्दम् अभिनन्दनं करोमि। मित्राणि, चातुर्वेद संस्कृत प्रचार संस्थानम् उत्तर प्रदेशः
संस्कृत सप्ताह से आयोजनं करोति। अस्य अध्यक्षाः भवन्ति परम सम्मान्याः विश्वविश्रुताः वैयाकरणाः आचार्य प्रोफेसर ब्रह्मदत्त चतुर्वेदी महोदयाः। चातुर्वेद संस्कृत प्रचार संस्थान उत्तर प्रदेशस्य उपाध्यक्षाः विश्वविश्रुताः कवयः अस्मदग्रजाः श्रीमन्तः डॉक्टर अरविंद कुमार तिवारी महोदयाः ये खलु अद्य अस्याः आशुभाषण प्रतियोगितायाः अध्यक्षतामपि करिष्यन्ति इति निवेदनमस्ति। सहैव उत्तर प्रदेशस्य डॉक्टर प्रांगेश कुमार मिश्र महोदयाः एते महान्तो दार्शनिकाः वेदान्तिनः श्री गोरक्षनाथ संस्कृत स्नातकोत्तर महाविद्यालये आचार्याः चातुर्वेद संस्कृत प्रचार संस्थानम उत्तर प्रदेशस्य महासचिवाः विद्यन्ते। अस्माकं मध्ये मुख्यातिथिरूपेण मार्गदर्शनं प्रदातुम् उपस्थिताः भविष्यन्ति संस्कृत जगति विश्रुताः विशेषेण ऑनलाइन वर्चुअल माध्यमेन जन जन सदने सदने जन जन वदने इतिवत् संस्कृतं प्रापयितुं कश्चित् भगीरथ प्रयासरतः अस्ति श्रीमान जगदानंद झा महोदयः उत्तर प्रदेश संस्कृत संस्थानस्य वरिष्ठ प्रशासनिक अधिकारी। तेषामपि संबोधनं वयं प्राप्स्यामः। वस्तुतः इयमस्ति प्रतियोगितायां विशेषेण प्रतिभागिनां भाषणं पुनश्च तेषां जौहरीवत् परीक्षणं कर्तुं तादृशाः कुशलाः निर्णायकाः अपेक्षन्ते। निर्णायकत्वेन अतिथिरूपेण अत्र पटले अस्माकं मध्ये समुपस्थिताः सन्ति त्रिमूर्तयः। तेषु विश्रुताः वैयाकरणाः डॉक्टर अम्बरीश कुमार मिश्र महोदयाः एते छपरा कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालयस्य अंगीभूते महाविद्यालये आचार्याः वर्तन्ते। बिहार कार्यकारिण्याः चातुर्वेद संस्कृत प्रचार संस्थानस्य बिहारे एते सचिवाः सन्ति। द्वितीय निर्णायकत्वेन अस्माकं मध्ये समुपस्थिताः सन्ति वेद विद्या समुपासकाः दर्शन शास्त्रे अध्ययन अध्यापन परायणाः श्रीमन्तः डॉक्टर अरविंद कुमार पांडे महोदयाः। राजकीय स्नातकोत्तर महाविद्यालय राजकीय महिला महाविद्यालय मऊ जनपदे एते आचार्याः सन्ति। चातुर्वेद संस्कृत प्रचार संस्थानस्य उत्तर प्रदेशस्य सचिवाः सन्ति। तृतीय निर्णायक अवनीन्द्र इति नाम वर्तते अरविन्द वा? अवनीन्द्र कुमार पांडे। जी अच्छा अस्माकं मया श्रवणे अरविन्द दोषः। उक्तं वा? अहमपि चिन्तितवान् यत् अरविन्दद्वयं कथं कुतः? नहीं, अरविन्दस्तु एकः एव। द्वितीयः अवनीन्द्रोऽपि नास्ति न कश्चित्। अतः परं डॉक्टर सर्वेश कुमार शाण्डिल्य महोदयाः येषां सुमधुरं मङ्गलाचरणं वयम् आदौ श्रुतम्। एते खलु दयानंद डीएवी महाविद्यालये पुरै जालौन मध्ये आचार्याः सन्ति। गतदिने बहु सम्यक्तया एतेषाम् आयोजनम् अस्माभिः प्राप्तम्।
समेषां तत्र एतेषां विदुषाम् अस्यां प्रतियोगितायां हार्दं हार्दम् अभिनन्दनम्। अस्मिन्नेव पटले चतुर्वेद संस्कृत प्रचार संस्थानस्य उत्तरप्रदेशस्य उपाध्यक्षाः परमादरणीयाः आधुनिकसाहित्ये नवनवरचनया सदा विख्याताः प्रोफेसर मंजुलता शर्मा महोदयाः अत्र विराजमानाः सन्ति। अत्र वेदविद्या समुपासकाः चतुर्वेद संस्कृत प्रचार संस्थाने सचिवाः राजकीय महाविद्यालय वाराणस्याम् आचार्याः श्रीमन्तः डॉक्टर प्रभात कुमार सिंह महोदयाः एवमेव किं वच्मि दर्शनं येषाम् आदौ जातं मया उक्तं येषां सान्निध्यं मिलति तदा सर्वं कुशलतां प्राप्नोति। अतः स्वसान्निध्येन सर्वं कुशलत्वं ये यच्छन्ति तादृशाः मित्रमणयः संस्कृतस्य संस्कृतप्राणाः श्रीमन्तः कुशलदेव महोदयाः एक बारं दर्शनं भवेत्। अत्र ते समुपस्थिताः सन्ति, तेषां महोदयानां हार्दं हार्दं स्वागतम् अस्ति। प्रियांसः प्रतिभागिनः अत्र समवेताः, भवतां समेषां हार्दम् अभिनन्दनं स्वागतं करोमि। इदानीं न किमपि अधिकम् उक्त्वा स्वागतम्। साक्षात् यतोहि आशुभाषणे केवलं 5-6 प्रतिभागिनः एव सन्ति। अस्माभिः वस्तुतः सूचना तु प्रसारिता आसीत् यत् प्रत्येकं प्रतियोगितायां 10 प्रतिभागिनः अपेक्ष्यन्त एव। संयोजकाः सचिवाः एवं चिन्तितवन्तः अपि कदाचित् आशुभाषण प्रतियोगितायां न मिलिष्यन्ति प्रतिभागिनः। अस्माभिः बहुधा प्रयासः कृतः, प्रचारः कृतः। संख्या केवलं 7 एव, किन्तु तेषु अपि इदानीं केवलं 5 मन्ये उपस्थिताः सन्ति, 6 उपस्थिताः सन्ति। पुनः अभवत् चिन्तनं किम् अस्य निरस्तीकरणं भवेत्, किन्तु अस्माकं मार्गदर्शकाः अद्यतन्याः प्रतियोगितायाः अध्यक्ष महोदयाः श्रीमन्तः डॉक्टर अरविंद तिवारी महोदयाः उक्तवन्तः नैव, त्रयः एव आगच्छेयुः, 5 एव आगच्छेयुः, कथं न। यदि वयं घोषणां कृतवन्तः स्म तर्हि तेषां प्रतियोगिता भवेत्। ते 5 इदानीम् आगताः, अग्रिमे कदाचित् वयं पुनः आशुभाषणं कारयिष्यामः तर्हि 10 भविष्यन्ति। अतः तेषाम् औदार्यं, तेषाम् अस्माकं कृते एतत् अनुशासनम् इति मत्वा सद्यः एव सर्वं चिन्तनम् 1 होरा पूर्वं सर्वं जातं। प्रायः सर्वे अत्र ये सम्मिलिताः सन्ति सर्वे जानन्ति 1 होराभ्यन्तरे एव सर्वैः सह वार्तां कृत्वा एतत् स्वरूपं सुनिश्चितं जातम्। अतः सर्वान् भवतः हृदयेन अभिनन्द्य प्रणम्य साक्षात् आशुभाषणाय चलामः। आशुभाषणं वस्तुतः सद्यः प्राप्त विषयोपस्थापनं भवति। ये अत्र प्रतिभागिनः सन्ति जानन्ति भवन्तः, तत्र सूचनायां लिखितम् आसीत् यत् तदानीमेव भवतां पुरस्तात् विषयः प्रदास्यते। तर्हि किं भवेत्, अध्यक्ष महोदयाः निर्णयं भवन्तः एव कुर्वन्तु। अत्र निर्णायक महोदयाः सर्वे सहमतिं यच्छन्तु यत् सर्वेषां कृते पृथक् पृथक् विषयः भवेत्, अथवा कश्चित् एकः एव विषयः इतः घोषितः स्यात्, सर्वे तस्मिन् विषये वदेयुः।
यद्यपि यथा नियमः भवति सर्वेषां कृते पृथक् पृथक् भवति। यदा ऑफलाइन भवति तत्र चीटिका भवति, स्थापयामः, आगच्छतु स्वीकरोतु, यः विषयः भवद्भिः प्राप्तः तस्मिन् विषये उपस्थापनीयः। किन्तु अत्र ऑनलाइन माध्यमेन यथा संस्कृतस्य दशा दिशा, संस्कृते जीविका, संस्कृतशिक्षायाः वैशिष्ट्यं, संस्कृतदिवसस्य महत्त्वम् इत्यादि विषयाः सन्ति। एतेषु विषयेषु किं सर्वेषां कृते पृथक् पृथक् दद्मः या त्रयः विषयाः भवेयुः, एतेषु कस्मिन्नपि विषये एते वदेयुः? भिन्न भिन्न विषयः स्यात्, यतोहि एते आसुभाषण इति नाम्नैव ज्ञायते, यत् तत्क्षणे एव विषयः प्रदातव्यः। अग्रे यदि इच्छा स्यात् चेत् एकस्यापि विषयस्य प्रदानं कर्तुं शक्यते। तर्हि प्रथमः प्रतिभागी अस्ति पुनीतः। पुनीतः उपस्थितः अस्ति? आं महोदय, नमस्कारम्। उपस्थितोऽस्मि। पुनीतः इदानीम् उपस्थितः। पुनीताय विषयप्रदानं निर्णायक महोदय, भवन्तः स्वपार्श्वे कस्मिन् कर्गदे नाम लेखनं कृत्वा विषयोपस्थापनं, उच्चारणम् इत्यादि विषयत्रये 10-10 अंकान् तत्रापि स्वपार्श्वे भवन्तः रक्षन्तु कृपया। सर्वेपि सम्मान्याः निर्णायकाः निवेद्यन्ते। तर्हि पुनीताय कश्चित् विषयः। चन्द्रकान्त महोदय, हाँ, पुनः अङ्कविभाजनं वदतु। कस्मिन् कस्मिन् प्रभागे करणीयम् अस्ति अङ्कविभाजनं? प्रथमं भवेत्, तत्र किं लिखितम् अस्ति नियमावल्याम्, एकनिमेषः, तदेव भवेत्। अस्मत्पक्षतः पृथक् न कुर्मः। गतदिने किं किम् आसीत् सर्वेश महोदय? भवतु तत्र उपस्थापनं प्रथमं भवेत्, उपस्थापनं, द्वितीयं विषयवस्तु, तृतीयं भाषाशुद्धिः। अत्र 10-10 अंकाः भवेयुः। पुनीतः प्रथमः प्रतिभागी, द्वितीयः प्रतिभागी अस्ति देवज्योतिः। गतदिने वाचनशैली यतोहि शुद्धोच्चारणं तत्र वाचनम् आसीत् खलु, तत्र तु अपि आसीत्। अत्र सम्यक् अस्ति, भाषाशुद्धिः भवेत्, विषयोपस्थापनं, भावः, शैली वा। तत्र विषय एतद् अपि आवश्यकं, यद् विषयवस्तु किम् अस्ति, विषये तैः तर्हि कं विषयं दद्मः भवन्तः? भवन्तु, अहमेव वच्मि। संस्कृतस्य स्थितिः, शिक्षा, रोजगारः, संस्कृतदिवसः, संस्कृतवर्षः इत्यादि विषये वक्तव्यमासीत्। तर्हि भवान् संस्कृतदिवसस्य महत्त्वम्, अद्य संस्कृतदिवसः अस्ति, अतः प्रथमप्रतिभागीरूपेण संस्कृतदिवसस्य महत्त्वम् इति विषयम् आदाय निमेषत्रयं भवतां कृते अस्ति। ओम सर्वेभ्यो नमो नमः। एक निमेष, 30 इदानीं टाइमर
दीयते भवन्तः स्वयं द्रष्टुं शक्नुवन्ति। निमेषत्रयमस्ति व्याख्यानकालः। तस्य व्यवस्था अस्ति चेत् तर्हि दीयताम्। आं ददामि। व्यवस्था तु अस्ति एव। आमां करोमि। तस्य अद्य नेट्वर्क् अपि सम्यक् चलति। दृश्यते? हाँ इदानीं दृश्यते। नै पुनः पुनः गतम्। आरभ्यताम्। सर्वेभ्यो नमो नमः। अद्यतन अस्मिन् अस्यां प्रतियोगितायां भवतां मम कृते दत्तः अस्ति संस्कृतदिवसः इति विषयः। सर्वे जानन्ति अस्माकं राष्ट्रे या कापि किमपि कोऽपि विषयः भवेत्, किमपि कार्यक्रमं भवति चेत् तस्य कृते एकः मुख्यः दिवसः वर्तते। इत्युक्ते तस्य तात्पर्यः तादृशः नास्ति यत् तस्य महत्त्वं केवलम् एकदिवसस्य कृते भवति एव, नैव। इत्युक्ते दिवसस्य अभिप्रायः वर्तते यत् तस्मिन् दिने वयं तत् विषये सम्यक्तया प्रसारयामः, चिन्तनं कुर्मः। तदैव अस्माभिः चिन्तनमस्ति यत् संस्कृतस्य कृते अपि एकः दिवसः भवेत्। एतदर्थम् अस्माभिः श्रावणपूर्णिमा इति संस्कृतदिवसः निर्धारितः जातः। वयम् अस्मिन् दिवसे संस्कृतस्य कृते किं किं कर्तुं शक्नुमः, संस्कृतजगति किं किं प्राचीनकाले आसीत्, किं किम् अद्यतने समये न आसीत्, किं किं करणीयं, किं किं स्थापनीयं, किं किं प्रचारणीयं, किं किं प्रसारणीयम् इति अस्माभिः चिन्ता करणीया भवति। पुनः तत् समाजे प्रचारणीयं, स्थापनीयं भवति एव। तस्मिन् दिवसे वयं मित्रैः सह, गुरुणा सह, मात्रा सह, पित्रा सह, भ्रात्रा सह ये केऽपि संस्कृत हितार्थं कार्यं कुर्वन्ति इच्छन्ति वा, तैः सह वयं मिलित्वा चिन्तनं कुर्मः, पुनः संस्कृताय कार्यं प्रारम्भं कुर्मः। अस्मिन् दिने वयं सङ्कल्पं धारयामः यत् यदि अद्य वयम् एतत् कार्यं प्रारम्भं कुर्मः चेत् जीवनपर्यन्तं संस्कृतस्य कृते एतत् कार्यं भवेत् एव अस्माभिः। तथैव अद्य संस्कृतदिवसः वर्तते। अस्माभिः अपि अस्माकं ग्रामे एतादृशम् एव एकं कार्यं कृतम्। अस्माभिः संस्कृतसप्ताह अन्तर्गते गृहे गृहे योजनान्तर्गते इति मत्वा कक्षा चालिता जाता। समयः अपि समाप्तः। सर्वेभ्यो नमो नमः। धन्यवादः। अस्तु। अग्रिमः प्रतिभागी अस्ति देवज्योति। भवतः कृते विषयः अस्ति अस्माकं जीवने संस्कृतशिक्षायाः महत्त्वम्। आम् महोदय टाइमर् स्थापयतु। किं सिद्धः अस्ति? आमां सिद्धः अस्मि।
तर्हि इदानीम् आरम्भं कुर्मः। भवतां समयः भवति, आरभ्यताम्। सर्वेभ्यो नमो नमः। सम्प्रति विषयः अस्ति अस्माकं जीवने संस्कृतस्य माहात्म्यमिति। एतस्य ज्ञानात् पूर्वम् अस्माभिः ज्ञातव्यं संस्कृतं किम् इति। वयं साधारणतया जानीमः यत् संस्कृता एका भाषा, परन्तु सा भाषा सर्वासां भाषाणां जननी इत्युच्यते। वयं याभिः भाषाभिः कथोपकथनं कुर्मः, व्यवहारं कुर्मः, ताः सर्वाः अपि भाषाः संस्कृतादेव समागताः। यथा वयं हिन्द्यामपि बङ्गभाषायामपि सर्वासु भाषासु अपि वयम् अद्यापि केचन शब्दाः काञ्चन शब्दान् प्रयुञ्जामः ये संस्कृते अपि प्राप्यन्ते। तर्हि अस्मात् अस्याः भाषायाः हिंदी भाषायाः बङ्गभाषायाः भवतु या कापि भाषा भवतु तस्याः भाषायाः उत्सरूपः अस्माकं संस्कृतभाषा इति। संस्कृतभाषायाः माहात्म्यं प्रचारः इत्यर्थं संस्कृतभारती इत्यादि संस्थाः बहुधा कार्यं कुर्वन्ति। एवं न केवलं भारतीयभाषासु अपि च विदेशीय भाषासु अपि अस्याः भाषायाः समृद्धिः, प्रसारः, प्रचारः सर्वमपि दृश्यते। एवं अस्मिन् क्षेत्रे जीविका अपि भवितुमर्हति। वयं तु सामान्यतया एव प्रश्नः भवितुमर्हति यत् संस्कृते कथं जीविका स्यात्, संस्कृतजीविका नैव स्यात् इति। परन्तु संस्कृतं केवलं भाषा एव न, संस्कृतम् अस्माकं संस्कारस्य उत्सरूपम् इति वक्तुं शक्यते। वयं संस्कृताः भवामः, तस्य अर्थः अस्माकं मध्ये संस्काराः स्युः। ते संस्काराः संस्कृतभाषातः एव समुत्पन्नाः इति ज्ञातव्यं। यथा अस्माकं धर्मशास्त्रेषु, नीतिशास्त्रेषु, कौटिल्य अर्थशास्त्रेषु किं कर्तव्यं, किम् अकर्तव्यं, कर्तव्यविचारः इति सर्वमपि अस्माभिः ज्ञातुं शक्यते। तथैव ते पुरा ऋषयः मुनयः अपि किं कर्तव्यं किं न कर्तव्यम् इति अस्माकम् अङ्गुलिनिर्देशनपुरस्सरम्। एवञ्च क्षुरस्य धारा निशिता दुरत्यय इत्याद्युक्तिभिः अस्मभ्यं दर्शितवन्तः यत् किं कर्तव्यं मया, कथं गन्तव्यम् इति। तर्हि संस्कृतं कथं पठनीयं, कथञ्च अस्मिन् विषये प्रचारः प्रसारः भवितुमर्हति इति आदौ अस्माभिः भाषाज्ञानं करणीयं। भाषां यदा वयं ज्ञास्यामः तदैव अस्मिन् विषये प्रचारः प्रसारः, उन्नतिः, जीविका इत्यादि सर्वमपि भवितुमर्हति। एवं संक्षेपेण उक्त्वा अत्रैव विरम्यते, समयः समाप्तः इति। सर्वेभ्यो नमो नमः। धन्यवादः। तृतीयः प्रतिभागी अस्ति मित्ररायः। नमो नमः महोदय। नमो नमः। भवतां कृते विषयः अस्ति संस्कृतस्य स्थितिः इत्युक्ते। अस्तु महोदय। स्थितिः इत्युक्ते अवगच्छति, दशा दिशा इति वक्तुं शक्नोति। निमेषत्रये समयः तदेव अस्ति। संस्कृतस्य स्थितिः का? अस्तु महोदय। टाइमर पुनः यदि प्रारम्भः भविष्यति तर्हि। आम् करोमि, एक निमेष। सिद्धः अस्ति? आमां महोदय। मित्ररायः अस्ति निर्णायक नाम आदिलेखनं। मित्ररायः विषयः अस्ति संस्कृतस्य स्थितिः का। आरभ्यताम्। अस्तु, यदा वयं सर्वेभ्यो नमो नमः। अद्य संस्कृतदिवसः अस्ति, अतः संस्कृतस्य का स्थितिः एतद् अस्माभिः ज्ञातव्यम्। अस्माकं देशः यदा परतन्त्रम् आसीत् तदा जनाः आगतवन्तः, मैक्स् मुलर् इत्यादयः। तेषां प्रभावः कियत् अभवत् यत् अस्माकं गुरुकुलं पिधानम् अभवत्,
अस्माकं संस्कृतस्य संवर्धनस्य यत् कार्यम् आसीत् तत् विधानम् अभवत्। पुनः अस्माकं ये पुराणाः आसन्, ये उपनिषदः, ये वेदाः आसन्, तेषां कथम् अनुवादम् एते कृतवन्तः यत् अद्य पर्यन्तं 200 वर्षानन्तरम् अपि अस्माकं संस्कृतस्य स्थितिः सम्यक् नास्ति। यदा वयं स्वतन्त्राः अभवं तदा अस्माकं पार्श्वे वर्षाः आसन्, अस्माकं पार्श्वे सर्वम् आसीत्, अस्माकं पार्श्वे राज्यमपि आसीत्, अस्माकं पार्श्वे सा गतिः अपि आसीत् यत् वयं संस्कृतं सम्यक्तया जनेभ्यः जनानां मध्ये प्रापयामः। परन्तु अस्माकं या सर्कार आसीत् तत् सम्यक्तया संस्कृतस्य प्रचार प्रसारं न कृतवती। पुनः अनन्तरं 65 वर्ष अनन्तरं संस्कृत दिवसः इति एका प्रकल्पना प्रारम्भः। तस्मिन् किम् अभवत्? तस्मिन् दिवसी संस्कृतस्य संवर्धनं भवेत्, संस्कृतस्य का महत्ता अस्ति, अद्यतन समाजे संस्कृतस्य का आवश्यकता अस्ति। एकदा संस्कृतं वयं वदन्तः स्मः यत् एतत् देवभाषा भूत्वा अपि तद् अद्य अस्माकं मुखे नास्ति। एतत् गौरवस्य विषयः नास्ति। देवभाषा भूत्वा सा भाषा लुप्ता अभवत्। तदपि कुतः? भारतः, भारतस्य भाषा भारते एव नास्ति। एतद् अस्माकं कृते बहु निन्दनीयः विषयः अस्ति। तस्य स्थितिः सम्यक् कर्तुं संस्कृत भारती एतादृशाः कतिपय जनाः आगत्य संस्कृत भारती सदृशं निर्माणं कृतवन्तः संस्थान्, येन संस्कृतस्य प्रचार प्रसारं भवेत्। परन्तु अहं स्वस्य मतं यदि अद्य स्थापयामि तदा अहम् एतदेव वक्तुम् इच्छामि यत् स्वतन्त्रता अनन्तरं संस्कृतस्य स्थितिः सम्यक् नास्ति। एतस्य कारणं वयं स्मः, यतोहि वयं संस्कृतं, संस्कृतमातुः सेवाम् एतादृशं चिन्तयित्वा तस्य सेवां न कृतवन्तः। अतः संस्कृतस्य एषा अद्य स्थितिः अस्ति। अतः अस्माभिः मिलित्वा संस्कृतस्य संवर्धनाय, संस्कृतमातुः सेवायाः निमित्तं कार्यं करणीयं, प्रतिदिनं, प्रतिवर्षं। धन्यवादः। धन्यवादः शोभनम्। अतः परम आयुषी अन्या उपस्थिता अस्ति? आम् महोदय। आम्। तर्हि इदानीं भवत्याः क्रमः अस्ति। भवत्याः कृते विषयः अस्ति संस्कृत शिक्षा कथम आवश्यकी। अस्तु, टाइमर स्थापयतु महोदय। संस्कृत शिक्षा कथम आवश्यकी इति विषयः। तर्हि भवत्याः समयः इदानीम् आरम्भः भवति। आरभ्यताम्। नमः श्रीमद्भ्यो महद्भ्यो भवद्भ्यः। उपस्थिता अत्र अहम् आयुषी आन्या कांश्चनान् संस्कृतस्य किं महत्त्वम् इति श्रावयितुं। बाल्यत्वात् यदि मज्जिह्वायाः दोषाः आचर्यन्ते चेत् अहं बालाः सुधीभिः औदार्येण क्षाम्यः। अतस्तावत् शृणोमः। संस्कृतात् संस्कृतर्गेया, संस्कृते सकला कला, संस्कृते सकलं ज्ञानं, संस्कृते किं न वर्तते। पुनः एकवारं सर्वेषां कृते मम नमस्कारः। संस्कृत भाषा विश्वभाषा अस्ति। विश्वस्य जीवदर्शनम् अत्र अस्ति। संस्कृत भाषा एकात्मतायाः भाषा अस्ति। अनादिकालतः अद्य पर्यन्तं भारतं, नेपालं, भूतानं, वर्मदेशः इत्यादि रूपेण सर्वेषां पूर्व यदि एका विशिष्टा संस्कृति, का सा विशिष्टा संस्कृतिः? एकात्मतायाः संस्कृति। एषा भाषा भारतीय संस्कृत्याः मूलधारः अस्ति। भारतीयानां रोमरोमेषु संस्कृत भाषा निविष्टा अस्ति। संस्कृत भाषा जनभाषा। भाषा इति शब्दं स्वीकरोतु। भायां रतं भारतं, भानां ज्ञानं, ज्ञाने रतं भारतं, तर्हि तादृशं ज्ञानशतं राष्ट्रम्। अद्य योगः इति विषयः संस्कृतजन्याः स्वीकुर्वन्ति।
योगः योगशास्त्रं संस्कृत वाङ्मयस्य प्रदानं विश्वे इदानीं सर्वत्र प्रसृतम् अस्ति। पातञ्जल योगसूत्राणि 1195 सन्ति। संस्कृतस्य अवकाशः अवसरः कियान् इति प्रश्नः। आयुर्वेदः इति संस्कृतस्य योगदानं। भगवद्गीता वेदान्तं ध्यानं यं किमपि ज्ञानं स्वीकुर्वन्तु सर्वेषामपि ज्ञानं संस्कृतस्य एव योगदानम् इदानीं वर्तते। अत्यंत वेगेन संस्कृत भाषा प्रचारः चलति। कोटिशः जनाः आयुर्वेदस्य अध्ययनं प्रारब्धवन्तः। कोटिशः जनाः भगवद्गीता इत्यस्य पठनस्य आरब्धं कृतवन्तः। कोटिशः जनाः अन्येषु बहवषु ग्रन्थस्य पठनस्य आरब्धं कृतवन्तः। तर्हि तेषां सर्वेषां मूलसूत्रम् अस्ति संस्कृतभाषा इति। संस्कृतभाषा माध्यमेन विश्वस्य पुनः भावैक्यं साध्यं। भविष्यत्कालः संस्कृतभाषायाः एव अस्ति। अतः मम एषा प्रार्थना अस्ति यत् सर्वेषां सर्वत्र सर्वेषु गृहे संस्कृतस्य आचरणं भवेयुः। संस्कृतस्य आचरणं बहु सम्यक्तया भवेयुः। एकैकं कृत्वा हि ग्रन्थस्य पठनपाठनं भवेयुः। अतः एतावत् उक्त्वा अहं मम वचनेभ्यः विरमामि। पुनः नमः संस्कृताय। सर्वेषां कृते बहु बहु धन्यवादः। नमस्कारः। जी धन्यवादः शोभनम्। इतोपि प्रतिभागिद्वयं केवलं। तर्हि अमीषा गिरि उपस्थिता अस्ति। अमीषा गिरि। अच्छा, इदानीं या उक्तवती वदन्ति आयुषी आर्या अस्ति वा आयुषी अन्या? आयुषी अन्या महोदय। अच्छा, अन्या इति। आम्। अमीषा गिरि। तावत् देवांशः आगच्छेत् यावत् अमीषा गिरि यदि न आयाति चेत् बाहर जाए। हाँ, देवांशः अन्तिमः प्रतिभागी अस्ति देवांशः। आं महोदय हाँ, तत्रास्मि। आगच्छतु पटले। टाइमर अत्र पुनः भवतां कृते आरब्धव्यम्। तर्हि भवतः कृते विषयः अस्ति संस्कृतेन रोजगारः, जीविका प्राप्तिः। संस्कृते रोजगारः। संस्कृते रोजगारः या संस्कृतेन कथं प्राप्नुमः, प्राप्स्यामः वा प्राप्स्यते इति। संस्कृते रोजगारः अथवा वृत्ति इति। रोजगार शब्द संस्कृत नास्ति, अतः संस्कृतेन वृत्तिः, वृत्तिप्राप्तिः। आमाम्। तर्हि सज्जः अस्ति भवान्, सिद्धः अस्ति? आं सिद्धोऽस्मि। तर्हि भवतां समयः इदानीम् आरभ्यताम्। अद्य अस्यां प्रतियोगितायां मम विषयः अस्ति यत् संस्कृते आजीविका। प्रथमं तु संस्कृतभाषा विश्वस्य प्राचीनतमा भाषा अस्ति। भारतीय संस्कृतेः तथा अस्माकं संस्कृतभाषायाः च अखण्डः सम्बन्धो अस्ति। संस्कृतभाषा न केवलं भाषा अपितु सम्पूर्णं जीवनं दर्शनम् अस्ति। अस्माकं ज्ञानम्, अस्माकं बुद्धिः, अस्माकं सम्पत्तिः च अस्ति। अस्माकं सभ्यतायां शताब्दशः अग्रे नेतुं वसुधैव कुटुम्बकम् इत्यस्य आदर्शान् साधयितुम् अस्माकं दायित्वम् अस्ति। संस्कृतभाषा न केवलं भारतीय संस्कृत विषये ज्ञानं ददाति अपितु संस्कृतस्य छात्रान् रोजगार क्षेत्रे अपि अपार संभावनां प्राप्तुं शक्नुवन्तः। सर्वकारीय, निजी, सामाजिक क्षेत्रेषु रोजगाराः वृत्तयः उपलब्धाः सन्ति। प्रतिवर्षं संस्कृत स्नातक पदवीं प्राप्ताः छात्राः संघ लोक सेवा आयोगस्य, राज्य लोक सेवा आयोगस्य च विविधेषु पदेषु आवेदनं कर्तुं शक्नुवन्ति। यथा
प्रशिक्षित स्नातक शिक्षकः, आङ्ग्लभाषायां तु TGT। ये छात्राः संस्कृतेन स्नातकपरीक्षाम् उत्तीर्णाः तथा अध्यापनशास्त्रे तु B.Ed इति प्रशिक्षणं प्राप्तवन्तः ते तु अस्य कृते आवेदनं कर्तुं शक्नुवन्ति। एते माध्यमिकविद्यालयेषु अनिवार्य अथवा वैकल्पिक विषयरूपेण संस्कृतस्य अध्यापनार्थं चयनिताः भवन्ति। तत्पश्चात् सेनायां धर्मगुरुः अपि, आङ्ग्लभाषायां तु JCO, हिंदी भाषायां तु धर्मगुरुः। अधिकारीयस्तरीय धर्माध्यापकस्य विज्ञापनं भारतीयसेनायाः भर्तिमण्डलेन समये समये क्रियते। संस्कृतेन स्नातकपरीक्षायाम् उत्तीर्णाः शारीरिकमापदण्डं च पूरयन्तः अभ्यर्थिनः अस्य योग्याः भवन्ति। तत्पश्चात् स्नातकोत्तर अध्यापकः अर्थात् आङ्ग्लभाषायां तु PGT। ये छात्राः संस्कृत भाषायां स्नातकोत्तर परीक्षायाम् अर्थात MA परीक्षायाम् उत्तीर्णाः तत्पश्चात् अध्यापन शास्त्रे अर्थात B.Ed इत्यस्य प्रशिक्षणं प्राप्तवन्तः ते छात्राः तु अस्य कृते आवेदनं कर्तुं शक्नुवन्ति। उच्च माध्यमिक विद्यालयेषु संस्कृत अध्यापनार्थं तेषां चयनं भवति। तत्पश्चात् अस्ति तु अनुवादकः। अनुवादकः तु महत्वपूर्णम् अस्ति। सामाजिक क्षेत्रेषु विभिन्नेषु सर्वकारीय प्रतिष्ठानेषु च विभिन्न भाषासु साहित्यस्य पत्रस्य च संस्कृत पत्रस्य च अनुवादार्थं ते नियुक्ताः भवन्ति। ये अभ्यर्थिनः संस्कृतेन स्नातक परीक्षायाम् उत्तीर्णाः अनुवादे डिप्लोमा च कृतवन्तः ते तु अस्य योग्याः भवन्ति। अत्र समयः समाप्तः। आम्, समयः समाप्तः। इत्येतावत् उक्त्वा अहं विरमामि। जयतु जयतु संस्कृतं, जयतु जयतु भारतम्। धन्यवादः। अमीषागिरी आगतवती। बहु सुन्दरं, सुन्दरतया सुष्ठुतया सर्वेपि प्रतिभागिनः सद्यः एव प्राप्तं विषयम् आदाय एवं निमेषत्रयं यावत् स्वकीयं गाम्भीर्यपूर्णं विचारं प्रस्तुतवन्तः। एतत् अस्माकं एतस्य आयोजनस्य साफल्यम् अस्ति। इयमेव वास्तविकी सफलता वर्तते। कथम् अद्यतनीयम् इदम् आयोजनं, पुनश्च कथं सर्वे अत्र समवेताः एतत् सर्वे जानन्ति, सर्वे व्यस्ताः सन्ति यत्र तत्र। अतः इदानीं कार्यत्रयम् अस्माकं पुरतः अस्ति। प्रथमा तु सूचना अस्ति यद् अद्य या प्रतियोगिता जाता या इतः पूर्वमपि या प्रतियोगिता जाता, सर्वासामपि प्रतियोगितानां तत्र परिणामः परश्वः इत्युक्ते 21 दिनाङ्के प्रातः तत्र समूहे स्थापयिष्यते। सायङ्काले वर्चुवल् कार्यक्रमे अत्र अन्ताराष्ट्रीय कविगोष्ठ्यां तत्रैव कविगोष्ठी अपि अस्ति, सम्पूर्तिसत्रमपि अस्ति, पुरस्कार वितरणम् अपि अस्ति। वितरणम् इत्युक्ते ऑनलाइन अस्ति, अतः घोषणा ततः भविष्यति। पुरस्कार भवतां खाता संख्यां नीत्वा तत्र प्रेषयिष्यते। तर्हि एषा तु सूचना अस्ति। द्वितीय निर्णायक पक्षतः अहम् इच्छामि कश्चित् अम्बरीश जी यदि समयः अस्ति चेत् निमेषद्वयं किं विचारणीयं बिन्दु एतेषां किमपि श्रुत्वा चिन्तितं स्यात् मनः चेत् किमपि उदीर्यताम् इति निवेदये। सादर निर्णायकानां पक्षतः भवतां संबोधनं। शास्त्रचिन्तकाः जी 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 श्रीमन्तः नमो नमः। स्वागतम्। नमो नमः। ध्वनि श्रूयते? आम् आम् स्वागतम्। एतेषां विषये खलु अत्र प्रतियोगिनः सन्ति, तेषां विषये किमपि वक्तव्यम् अथवा स्वातन्त्र्येण किमपि वक्तव्यम्? न, तेषां कृते एव केवलं किमपि यथा उक्तवन्तः। आम्, सर्वे प्रायः स्वविषयम् अधिकृत्य उक्तवन्तः। प्रायः
यद्यपि विषयः तादृशः एव आसीत् यत् संस्कृतम् अधिकृत्यैव वक्तव्यमासीत्। प्रथमः यः विषयः आसीत् संस्कृत दिवसस्य महत्त्वम्, अथवा द्वितीयः विषयः जीवने संस्कृतस्य उपयोगिता अथवा संस्कृतस्य वर्तमान स्थितिः, तथैव संस्कृत शिक्षा किमर्थम् आवश्यकी, संस्कृते जीविका, एते विषयाः प्रदत्ताः आसन्। प्रायः सर्वे प्रतियोगिनः स्वविषये उक्तवन्तः। भाषायां भेदः आसीत्। कश्चन परिशुद्धं परिशुद्धेन संस्कृत माध्यमेन स्वकीयं भाषणम् उक्तवान्। कश्चन किंचित दोषयुक्तं। तो भाषायां तु तत्र विभेदः वर्तते, परन्तु विषयवस्तुषु प्रायः सर्वे स्वकीयं विषयवस्तु नीत्वैव उक्तवन्तः। किंचिदेव काले एते सर्वे सन्नद्धाः अभवन्। साक्षात् विषय प्रदानम् अभूत् एते उक्तवन्तः इति एतेषां शौर्यं वर्तते। एतेषां कृते अस्माकम् इत्युक्ते वयं सर्वे साधुवादं दास्यामः यत् एते किंचिदेव काले सद्यः उपस्थितो भूत्वा स्वकीयं विषयम् उक्तवन्तः। सर्वेभ्यः साधुवादाः। बहुशः धन्यवादाः। वस्तुतः सर्वेषां किंचित किंचित वक्तव्यं श्रोतव्यं भवति चेत् तद्वरं, किन्तु सर्वं दृष्ट्वा अद्य महान् उत्सवः अस्ति, तत्र अयं महोत्सवोऽपि अस्ति। अतः निर्णायकेभ्यः सर्वेभ्यः सहृदयेभ्यः हृदयेन धन्यवादं वच्मि। धन्यवाद ज्ञापनम् अन्ते अस्ति, सचिव द्वारा करिष्यते। किन्तु इदानीं साक्षात् अस्माकं मध्ये येषां प्रतीक्षा आसीत्, अद्य आशुभाषण प्रतियोगितायां मुख्यातिथिरूपेण ये निवेदिताः उत्तरप्रदेश संस्कृत संस्थानस्य पदाधिकारिषु अन्यतमाः, अस्माकं संस्कृत प्रचारकाणाम् अन्यतमाः श्रीमन्तः डॉक्टर जगदानंद झावर्याः अत्र समुपस्थिताः सन्ति पटले। एतेपि प्रायः अत्र अद्यैव एते निवेदिताः। प्रायः सर्वे अद्यैव होराभ्यन्तरे ऐसे कार्यक्रमस्य चिन्तनम् एव होराभ्यन्तरे एव जातम् इति तु मया आदौ एव उक्तं। यतोहि पत्रे घोषणा श्वः भवित् आसीत् यद् एषा प्रतियोगिता श्वः भवितव्या अस्ति, किन्तु श्वः अन्यः छन्दोगानस्पर्धा कृता। स्वस्थनीया या प्रतियोगिता अस्ति सा अद्य जाता। अतः तदर्थं भवन्तः सर्वे निवेदिताः अत्र समुपस्थिताः इति महान् उत्साहः, महता हर्षस्य च प्रसङ्गः। अतः न किमपि अधिकं समयं नीत्वा, ये खलु निरन्तरं संस्कृताय किमपि यदि अहं तथा वच्मि यत् यत्र अस्माकं संस्कृत प्रचाराय या संस्कृतस्य कथं विकासः भवेत् इति दृष्ट्या यत्र अस्माकं चिन्तनं समाप्तं भवति, ततः येषां चिन्तनम् आरब्धं भवति इति मदीयं चिन्तनम् अस्ति। तथा सन्ति अस्माकम् अद्यतन कार्यक्रमस्य मुख्यातिथिवर्याः श्रीमन्तः जगदानंद झा महोदयः।
यतोहि यदा कदाचित् अहं किमपि कुत्रापि वदामि चेत् तथा अग्रे निश्चयेन योजयित्वा एते एवं भवति, यदा कदाचित् पूर्वतः एव एते चिन्तयन् मनसि सर्वं स्थापितः। अतः एतेषां या सपर्या वर्तते, एतेषां या साधना वर्तते, सा अस्माभिः दर्शनीया, श्रवणीया, आदरणीया। तर्हि तदर्थं निवेदयामि श्रीमन्तं झावर्यं। स्वागतमस्ति। प्रणति पुरस्सरं स्वागतम्। नमांसि नमांसि भूयो भूयः अत्र समुपस्थिताः चातुर्वेद संस्कृत प्रचार संस्थानस्य महासचिव महोदयाः, अन्ये च पदाधिकारिणः, डॉक्टर चंद्रकांत दत्त शुक्लवर्याः, अम्बरीश मिश्र महोदयाः, अवनीन्द्र कुमार पांडे महोदयाः, अरविंद तिवारी महोदयाः, डॉक्टर सर्वेश कुमार खांडिल्य महोदयाः, अन्ये च अत्र प्रतिभागिनः। वसा बहु किमपि उक्तं यत् चंद्रकांत दत्त शुक्ल महाभागेन तत्तु अस्माकं मानवर्धनाय नाहं तादृशः एते छात्रजीवनादेव संस्कृतस्य प्रचारदिशि कार्यरताः सन्ति। आदिष्टे संस्कृत सप्ताहः प्रचलति, तेषु चातुर्वेद संस्कृत प्रचार संस्थानं द्वारा अपि संस्कृत सप्ताहस्य आयोजनं भवति इति तु प्रमोदस्य विषयः। यथा अहं पश्यामि, छन्दोगान स्पर्धा भवतु वा सद्य भाषण स्पर्धा, आशु भाषण स्पर्धा, या काचित् स्पर्धा भवतु, तेषां योजनं यावत् रुचिपूर्णम् अस्ति, छात्रस्य ज्ञानवर्धनाय तत्सर्वं बहु उत्तमं संस्कृतनिष्ठम् अस्ति। संस्कृतस्य यादृशी स्थितिः अधुना अस्ति, वृत्तिरूपेण दृश्यते यत् संस्कृते वृत्तिरस्ति अथवा नास्ति। सर्वत्र वृत्ति अन्वेषणं जायमानम् अस्ति। तो संस्कृते अपि वृत्तिः, अत्र रोजगारः कथमस्ति इति धर्मदास चतुर्वेदी महोदयानां प्रणतिपूर्वकं स्वागतं व्याहरामि। अत्र समुपस्थिताः न सन्ति, तथापि तेषाम् आशीर्वचनांसि अस्माकं पार्श्वे वरीवर्ति इति प्रमोदस्य विषयः। तो संस्कृतं यदस्ति, ज्ञानपरंपरा यत् अस्ति, संस्कृतस्य ज्ञानपरंपरा, अक्षोण ज्ञानपरंपरा, एषा परंपरा एका तु अस्ति यत्र मोक्षदायिनी विद्या एषा वर्तते, अजिह्मा राजपद्धतिरूपेण कथ्यते। अपरञ्च वृत्तिरूपेणापि अस्ति, उभयपक्षमपि अस्ति। आयुर्वेदं भवतु वा शिक्षाशास्त्रं भवतु वा यत्किमपि अस्ति, संस्कृते अस्ति। अधुना सद्यः ये केचन प्रबोधं ददति, ते अपि संस्कृतं पठित्वा एव वाक्चातुर्येण सर्वान् विषयान् स्थापयन्ति। गीतायाः श्लोकम् उद्धृत्य, महाभारतस्य श्लोकम् उद्धृत्य सर्वान् बोधयन्ति। ते अपि वृत्तिरूपेण कार्यं कुर्वन्ति। तो संस्कृते बहु किमपि अस्ति, आत्मोन्नतये अस्ति। पतंजलिना उक्तं किमर्थम् अध्ययनम्? उत्तरमासीत् ब्राह्मणेन निष्कारणो धर्मः षडङ्गो वेदो ध्येयो ज्ञेयः। ज्ञानरूपेण सर्वं वृत्तिरूपेण भवतु एवं मा भवति। ज्ञानरूपेण आनंद यत्र अवाप्तिः भवति, क्षुधा यत्र
क्षुधायाः पीडा यत्र न भवति अनन्तरं या यात्रा अस्ति जीवनस्य तदर्थं संस्कृतस्य आवश्यकता भवति। तो संस्कृते तु बहु ज्ञान परंपरा अस्ति, विज्ञानम् अस्ति, सर्वम् अस्ति। सहस्रवर्षं यावत् संस्कृते चिन्तनं लेखनं सर्वम् अभवत् जातम्। यादृशी ज्ञानराशि संस्कृत भाषायां निबद्धा अस्ति तादृशी ज्ञानराशि अन्यासु भाषासु अधुनापि नैवोपलभ्यते। तु आध्यात्मिक चेतनायाः प्रादुर्भावः संस्कृते एव अस्ति। तांत्रिक साधना अस्ति अत्र, वैदिकी विचारधारा अस्ति अत्र। तो समेषाम् अत्र समन्वयः दृश्यते। मन्यन्ते जनाः यत् संस्कृतं केवलं पूजा पाठ इत्यादि निमित्तं भवति अस्ति, परन्तु अत्रैव नास्तिक दर्शनस्य अपि प्रादुर्भावः जातः। चार्वाक दर्शनस्य तेषां श्लोकानि अपि मिलन्ति, कामशास्त्रस्यापि मिलति, राजशास्त्रस्यापि मिलति। सर्वासां शास्त्राणां प्रादुर्भावः संस्कृतभाषायाः माध्यमेनैव अधुना आधुनिकभाषासु पाठ्यते। तो संस्कृतविषये वयं संस्कृतग्रन्थं पठामः। यत् पाठ्यक्रमेषु अस्ति तत्तु अस्ति एव। एतद् अतिरिच्य अन्यमपि पुस्तकं पठनीयं। तेन ज्ञानस्य विकासः जायते। अहमपि प्रतिदिनं नूतनं किमपि पुस्तकं पठामि। सहस्रवर्षपूर्वं किं रचितं, किं लिखितं, तादृशी स्थितिः का आसीत्, तस्मिन् समये सामाजिकी स्थितिः, सांस्कृतिकी स्थितिः का आसीत्, तत्र भूगोलस्य वर्णनम् अस्ति, इतिहासस्य वर्णनम् अस्ति, बहु किमपि तत्र दृश्यते। तत्सर्वं संस्कृतग्रन्थेनैव ज्ञायते। ह्यः एव मया आमुखपटले दृष्टं भूमिहार इति एका जातिः अस्ति बिहारप्रान्ते। तो भूमिहारस्य उत्पत्तिः कदा जाता अस्मिन् विषये तत्र चर्चा भवति, आमुखपटले भवति स्म। कोलकाता नगरे एकः संस्कृतविद्यालयः महाविद्यालयः अस्ति। तत्र एकेन 14 शताब्द्याः लेखकेन भूमिहार जाति उपरि वंशावली लिखिता अस्ति। तत्र तेन ज्ञायते यत् 14 शताब्द्याम् अपि भूमिहार तस्य जात्याः प्रादुर्भावः आसीत्। तो नृविज्ञानरूपेण यदि पठनीयं चेत् संस्कृतज्ञानं बहु महत्वपूर्णम् अस्ति। जातिविभाजनं कथं जातं, के कुत्र आगत्य कुत्र वासं विहितवन्तः। तो राजवंशावली भवतु वा अन्यवंशावली भवतु, तस्य ज्ञानं, शिल्पशास्त्रस्य ज्ञानं संस्कृतमाध्यमेनैव भवति। तो संस्कृते तु बहु किमपि अस्ति। यावत् जीवनं पठामश्चेत् न्यूनमेव भविष्यति। पुनः अद्य संस्कृतदिवसः अस्ति। आसप्ताहं यावत् संस्कृतसप्ताहस्य आयोजनं भविष्यति। तत्र यथा कथाचित् भवेत्, पुस्तकवितरणं भवतु वा, ज्ञानदानं भवतु वा, प्रबोधनं भवतु वा, येन केनापि रूपेण संस्कृतस्य प्रसारः भवेत्। गते वर्षे राज्यसभायां सभाध्यक्ष महोदयेन तत्र यः मानव संसाधन विकास मंत्री अस्ति तं निर्देशं दत्तवान् यत् अत्र ये राज्यसभायां सदस्याः सन्ति सर्वान् एकम् एकं वेदपुस्तकं ददातु इति। तो तदपि ज्ञानवर्धकं भवति पुस्तकवितरणं। न्यूनं पुस्तकं यथा चातुर्वेद संस्कृत प्रचार संस्थानम् इति पक्षतः वितरणं जायते, प्रतियोगिता भवति इत्यादिकं। तो किञ्चित् एतदपि यदि करोमि चेत् वरं भविष्यति। उत्तर प्रदेश संस्कृत संस्थान पक्षतः एतदर्थं धनमपि दीयते। किञ्चित् स्वकीयं धनं मेलयित्वा संस्कृते किमस्ति, संस्कृत ज्ञान भारतीय ज्ञान परंपरा किमस्ति इति विषये यदि लिखित्वा मुद्रापयित्वा च समाजे वितरणं जायते चेत् सामाजिकाः पठिष्यन्ति संस्कृते किमस्ति। तो इत्येव संस्कृत सप्ताहस्य सफलता भविष्यति।
इत्येव उक्त्वा विरणामि। अन्यत् तु वार्ता चर्चा इत्यादिकं भवति एव, भूयो भूयः नमांसि। हार्दाः धन्यवादाः। बहु शोभनं। भवद्भिः स्वानुगुणम् अस्मदपेक्षितं तत्सर्वम् उपस्थापितम्। अपि च यच्च इदानीम् आवश्यकं साहित्यिकं भवतु, प्रचार विषयकं भवतु, अस्माकं कृते किमपि अवधेयं वा भवतु, एतत् सर्वं सूत्ररूपेण भवतां संबोधने वयं प्राप्तवन्तः। मान्याः मुख्यातिथिमहोदयाः, भवद्भ्यः आयोजनसमितिपक्षतः धन्यवादाः वितीर्यन्ते, समर्प्यन्ते। पुनरपि यदा चातुर्वेद संस्कृत संस्थान पक्षतः भवताम् आह्वानम् आमन्त्रणं भवति चेत् भवताम् उपस्थितिः भविष्यति इति हार्दिकीं कामनां समर्प्य अग्रे सरामि। इदानीं साक्षात् अध्यक्षीयम् अस्ति। अध्यक्षीयं वचनं श्रोतुं वयम् अग्रे सरामः। यच्च अस्याः प्रतियोगितायाः अथवा अद्यतनकार्यक्रमस्य सः अंशः नूनमेव ग्राह्यः, यतोहि संस्कृतदिवसः। संस्कृतदिवसम् अभिलक्ष्य पृथक्तया अस्माभिः चिन्तितं पूर्वम् आसीत् यत् अहं झावर्यं किमपि अन्यम् आदाय द्वित्राः उपविश्य ऑनलाइन माध्यमेन अद्य किमपि संस्कृतचिन्तनं कुर्यामः, किन्तु व्यस्तता अस्ति, सर्वे यत्र तत्र व्यस्ताः भवन्ति। अद्य 10 निमेषाः एव अवशिष्टाः आसन् 6:30 कार्यक्रमे। तदा मम प्रतिवेशी दूरवाणीं कृतवान्, भ्राता बहु आवश्यकम् अस्ति, भवान् 10 निमेष कृते मया सह चलतु, अमुक चिकित्सकः कुत्र उपविशति। तस्याः पत्न्याः स्वास्थ्यम् अत्यन्तं किमपि तथा जातम्। अतः तं परिवारम् आदाय अहं तत्र अगच्छामि। तत्र चिकित्सक महोदयम् उक्त्वा यदयम् अस्मदीयः अस्ति, कृपया शीघ्रता विधेया। पुनः ततः साक्षात् अहम् एतदर्थम् अत्र आगमने निवेशत्। एतत् सर्वम् इति घटना अद्यैव सर्वं भवितव्यम् आसीत्, अतः इति वदामि। भवतु। स्वास्थ्यमपि शनैः शनैः वदति यत् शीघ्रम् अध्यक्षमहोदयस्य आमन्त्रणं भवेत्। अतः चातुर्वेद संस्कृत प्रचार संस्थान उत्तर प्रदेशस्य उपाध्यक्षाः, अद्यतन कार्यक्रमस्य अध्यक्षाः श्रीमन्तः डॉक्टर अरविंद कुमार तिवारी वर्याः ये खलु विराजन्ते, ते सादरं सविनयं निवेद्यन्ते संस्कृत दिवसम् अभिलक्ष्य स्वकीयं संबोधनं प्रस्तोतुं। मान्याः प्रणतिपुरस्सरं प्रार्थन्ते। ओम वाग्देवतायै नमः। सम्माननीयाः चंद्रकांत दत्त शुक्ल महोदयाः, मुख्यातिथि महोदयाः श्रीमन्तः झा महोदयाः, डॉक्टर कुशलदेव महोदयाः, सर्वेश शांडिल्य जी,
अवनेन्द्र जी एवं प्रभात महोदयाः सहैव शास्त्रचिन्तकाः अम्बरीश मिश्र महोदय अद्य अत्यन्तमेव सुन्दरं सर्वमपि प्रतियोगिता जातम् अस्माभिः साक्षात् अक्षीकृतम्। आसु भाषणेपि यद्यपि संख्या अधिका नासीत् तथापि ये यावन्तः अपि तत्र आशु भाषणे सज्जां कृत्वा उपस्थिताः अत्यन्तमेव सारगर्भितं भाषणं दत्तवन्तः। यथा वा विषयः प्रदत्तः मन्ये संस्कृतभाषायाः महत्त्वं संस्कृते आजीविका रोजगार शब्दस्य कृते अस्माकं स्मृतिवचनेषु आजीविका जीविका शब्दः एव प्रयुक्तः कामन्दकीय नीतिसारे। संस्कृते आजीविका वर्तते न वा इति विषयं समादाय अस्माकम् एकेन प्रतिभागिना अत्यन्तमेव सुन्दरं सहैव एकेन अन्येन संस्कृतं कथम् एतत् जातम् आङ्ग्लैः एवं कृतम् इति तस्य यः रोषः आसीत् प्रतिभागिनः सः विश्रोतव्यः आसीत्। एकः उक्तवान् यत् संस्कृते आजीविका एतावती वर्तते सर्वत्र परीक्षासु संस्कृतमस्ति एवमेव सर्व तेषां सम्भाषणे तेषां भाषणे भाषायाः शुद्धिरपि आसीत्। सत्वरमेव यथा आशु भाषणमस्य नामेव वर्तते अतः आशु एव एते सर्वेपि अस्माकं प्रतिभागिनः भागं गृहीतवन्तः सर्वमपि उक्तवन्तः। अतः ते सर्वेपि प्रतिभागिनः धन्यवादार्हाः सन्ति। अनेनैव प्रकारेण भवद्भिः सदैव जीवने अग्रे गन्तव्यमिति। नाधिकं समयम् अहं गृह्णामि तथापि किञ्चित् वच्मि। यथा वा अग्रजवर्याः श्रीमन्तः जगदानन्द झा महोदयः उक्तवन्तः संस्कृतं मोक्षदायकम् अस्माकम् अत्यन्तमेव समीचीनम्। भारतीय ज्ञान परंपरायां राष्ट्रीय शिक्षा नीतौ ये आयामाः गृहीताः सन्ति तत्र भारतीय ज्ञान परंपरा अपि इत्येकं शीर्षकम् उपलभ्यते इंडियन नॉलेज सिस्टम इति नाम्ना। इमं विषयम् अधिकृत्य सर्वत्र व्याख्यानानि क्रियमाणानि सन्ति किन्तु अस्य स्वारस्यम् एतदेव वर्तते यत् अस्माकं यद्धि ज्ञानं गणितज्ञानं ज्योतिषज्ञानं भूमण्डले यत्र कुत्रापि ज्ञानस्य लवमात्रमपि नासीत् तदानीन्तनाः अस्माकम् एते तदानीन्तनाः भारतस्य दार्शनिकाः सर्वमपि जानन्ति स्म। यथा अस्माकं गुरुमहोदयाः प्रातस्मरणीयाः आचार्य वासुदेव द्विवेदी गुरुवर्याः लिखन्ति अरबों को गिनती सिखलाया सत्यमेतत्। अद्यैव अहं कस्यचित् भाषणं शृण्वन् आसम् अत्यन्तमेव सः सुन्दरम् उक्तवान् यत् अरबी भाषायां संख्यावाचक ये शब्दाः सन्ति तेषां शैली संस्कृतात् एव गृहीता वर्तते। यथा वा एकादश एकदश तथैव एकादश कृते अरबी भाषायाः शब्दः तथैव प्रयुक्तः यथा वा एकं पूर्वं दश पश्चात् इयमेव शैली गृहीता वर्तते। स्पष्टमेतत् यत् भारतीय ज्ञान परंपरा सुदृढ़ा अत्यन्तमेव प्राचीना वर्तते। इतः एव मनुस्मृतावपि तु सर्वं प्रोक्तमेव। यतोहि भारतीयं ज्ञानं केवलम् आजीविकायै एव न भवति। आजीविकायां ये लग्ना भवन्ति ते तु अन्धः तमः प्रविशन्ति। अन्धः तमः प्रविशन्ति ये विद्याम् उपासते। आजीविकोपजीविनः अविद्याम् उपासते। ते अयः जनः कैवल्यार्थं
संस्कृतं समुपासते स जनः एव विद्ययामृतमश्नुते इति उपनिषद भावः वर्तते। अतः चरित्र निर्माणार्थं यावत् ज्ञानम् अस्माकं संस्कृते वर्तते, यथा वा वृत्तं यत्नेन संरक्षित वित्तम् आयाति याति च क्षीणो वित्ततः क्षीणः वृत्ततस्तु हतो हतः, अयं भावः अन्यत्र क्वचिदपि न लभ्यते। अस्माकं सामान्या स्मृति मनुस्मृति विशिष्टा वर्तते। भोजन काले कथं केन प्रकारेण उपवेष्टव्यम् आर्द्रपादस्तु भुञ्जीत, एतद् वैज्ञानिकं ज्ञानं यदि भारतीय ज्ञान परंपरायाम् अस्ति तर्हि मनुस्मृतौ वर्तते। किन्तु जनाः ये मूर्खा भवन्ति मनुस्मृतिं पठन्ति एव न त्यजन्ति। आर्द्रपादस्तु भुञ्जीत, सामान्य भोजन प्रकरणे एतद् उक्तम्। गीला पैर भोजन यानी पैर धोकर भोजन करना। वैद्याः अपि वदन्ति यतो हि पाद प्रक्षालनेन सः अग्निः उपरि प्रयाति भुक्तम् अन्नं पचति, आर्द्रपादः न शयीत। ज्ञान परंपरा अस्माकीना एतादृशी वर्तते। अतएव सर्वप्रथमम् अस्माकं शास्त्रकारैः एतत् ध्यातव्यम्। संगच्छध्वं वदध्वं संगो मनानसि जानतां देवा भागं यथा पूर्वे संघे शक्ति कलियुगे। एतत् सर्वमपि वैदिकं ज्ञानं प्राचीन भारतीय ज्ञान परंपरा में शिक्षयति। अधिकं किं ब्रूमः, भवन्तः पश्यन्तु अस्माकं इदानीं देशे नवीन शिक्षानीतिः तु नास्ति, राष्ट्रीय शिक्षानीतिः वर्तते। तत्र तत्र प्रोक्तं नवाचारः नवाचारः नवाचारः। किम् अस्माकं भारतीय ज्ञान परंपरायां नवाचारः नासन्। पूचु टूपु एते उदिताः। अयमेव प्रथमः नवाचारः अस्माकं संस्कृत भारतीय ज्ञान परंपरायां। कु इति कथनेन क ख ग घ ङ प्रत्याहाराणां वैज्ञानिकं यादृशं रूपं नवाचारात्मकं वर्तते तत्तु अस्माकं संस्कृत ज्ञान परंपरायामेव वर्तते। तथापि जनाः इदानीं नवाचारम् अपवादः उत्सर्गः वा कर्तव्यः, अयं नवाचारः एव वर्तते। अतः अस्माकम् एतद् सर्वमपि एकं व्याख्यानमेव वर्तते। यद्धि मन्ये त्रयोविंशति तिथौ काशी हिंदू विश्वविद्यालये राष्ट्रीय संगोष्ठ्यां प्रस्तुष्यते, तस्यैव अंशम् अहमत्र वच्मि। नादिकं सर्वं वदिष्यामि, कालः अधिकः व्ययी भविष्यति। किन्तु भवन्तः सर्वे जानन्तु पाणिनीय शिक्षायां किम् उक्तं, यथा व्याघ्री हरेत् आद्येव कुसुम प्रसूतमये यस्याः भवत्युत्सवः सेयं याति शकुन्तला। अभिज्ञान शाकुन्तलं केवलं नाटकं नास्ति। अहं तु मन्ये मम विशिष्टम् अनुसन्धानमस्ति यत् प्रकृति तत्त्वानां विवेचनम् अस्ति। या सृष्टिस्रष्टुराद्या अष्टमूर्तिः शिवः यः स्तुतः, तत्र प्रकृतेः अङ्गानि एव आरंभात् अंतपर्यन्तं वर्णितानि सन्ति। यथा वा अग्नितत्त्वं स्यात्, जलतत्त्वं स्यात्, सूर्यः चन्द्रः वा स्यात्, पृथ्वी वा स्यात्। अतः अहं मन्ये यत् शृङ्गाररसव्याजेन महाकवि कालिदासः भारतीय ज्ञान परंपरायाः संरक्षणमेव कृतवान् वर्तते। अस्माकं ज्ञानं तु लोके निहितमस्ति।
अतएव तु ब्रवीति महर्षि कण्वः यत् वनौकसः सन्तोऽपि लौकिकज्ञाः वयम्। अनेन प्रकारेण अस्माकं शास्त्रेषु अस्माकं संस्कृते वा सर्वत्र यत्र तत्र सर्वत्र भारतीय ज्ञान परंपरा निहिता वर्तते। अस्माकम् आशु भाषणस्य अयं क्रमः अपि अस्माकं प्रतिस्पर्धिषु केवलम् इमामेव भारतीयां परंपरां यथा कंठीकरण प्रतियोगिता भवति स्म। शास्त्राणि आरंभे सर्वेपि कंठीकुर्वन्ति स्म, पुनः उच्च शिक्षायाम् आगत्य भाष्यम् अर्थं सर्वमपि जानन्ति स्म। तेन शास्त्रं रक्ष्यते। यथा वा प्रतिभा अन्वेषण परीक्षायाम् अस्माभिः वाल्मीकि रामायणस्य पाठः कार्यते। यदि प्रथमः सर्गः कंठस्थः तर्हि यदि छात्रावस्थायामेव सः कंठं कृतवान् वर्तते, यदि अग्रे गमिष्यति सभायां वदिष्यति तर्हि अयं विद्वान् इयं विदुषी तत्त्वानि अपि स्फोटयितुं समर्थः भविष्यति। ये अस्माकं कथावाचकाः ये वा भाषणकर्तारः प्रत्येकां पंक्तिं दर्शं भाषन्ते, तैः स्वाध्ययन काले कंठपाठ प्रतियोगितायां भागः न गृहीतः आसीत् इति अनुमातुं शक्यते। अतः इदानीं भवन्तः प्रतिभागिनः यत् किञ्चित् अपि उक्तवन्तः तत् जीवने धारयन्तु, अग्रे गच्छन्तु, तदैव अस्माकं भारतीय ज्ञान परंपरा इयं सुरक्षिता संरक्षिता भविष्यति। एतावदेव उक्त्वा अहं भवद्भ्यः सर्वेभ्यः प्रतिभागिभ्यः शुभाशंसनं धन्यवादांश्च प्रदाय शुभकामनां कुर्वाणः। भवताम् उज्ज्वल भविष्यस्य मुहुः शुभकामनां कुर्वाणः विरमामि। जयतु संस्कृतं, जयतु भारतम्। नमो नमः। नमो नमः। हार्दिक धन्यवादाः। वस्तुतः भवद्भिः भारतीय ज्ञान परंपराम् आदाय यो हि विचारः प्रस्तुतः, अस्माभिः चिन्त्यते यत् वस्तुतः या भारतीय ज्ञान परंपरा वर्तते संस्कृतं विहाय तस्याः भारतीय ज्ञान परंपरायाः प्रथमं तु कल्पनामपि कर्तुं न शक्यते। किन्तु नवशिक्षा नीतिः किं तदनुगुणं तादृशं प्रारूपं रचितवती वा, किं नवशिक्षा नीतौ तादृशं किमपि प्रारूपं प्रदत्तम् अस्ति येन भारतीय ज्ञान परंपरा या वास्तविकी वर्तते। भवतु नाम तत्तु इदानीं यां परंपरां वयं जानीमः, यां परंपरां वयं वदामः, सा परंपरा तु शास्त्रेषु निहिता अस्ति, किन्तु अनुवाद माध्यमेन इदानीं सा परंपरा अन्यस्यां भाषायां गता। इदानीं संस्कृतस्य सा परंपरा न जाता इति मम चिन्तनम्। भवद्भिः सह अस्माकं निरन्तरं चिन्तनं भवति। कदाचित् वयम् एतस्मिन् विषये अग्रे कथं प्रापयामः, यदि एतत् चिन्तनं सम्यक् अस्ति, यत् विना भारतीय ज्ञान परंपरां संस्कृतं भारतीय ज्ञान परंपरां कथं नवशिक्षा नीतिः रक्षितुं समर्था। या भारतीय ज्ञान परंपरा वास्तविकी यथा भवद्भिः या सृष्टि सृष्टुराद्या माध्यमेन या विभिन्न प्रासंगिक प्रसंग माध्यमेन भवद्भिः उपस्थापिता, वस्तुतः इयमेव अस्ति परंपरा। किन्तु अद्यतन ये भाषाविदः सन्ति, ये नीति शिक्षाविदः सन्ति, शिक्षा नीतिविदः निर्मातारः, ते किम् एतां परंपरां जानन्ति, पठितवन्तः? मम उत्तरम् अस्ति न। अतः निश्चयेन भवन्तः एतस्मिन् विषये चिन्तनं करिष्यन्ति।
पुनः मध्ये मध्ये वयम् एतस्मिन् विषये वार्तां करिष्यामः। अवश्यं झण्डोत्तोलनं जायमानम् अस्ति यत् नवशिक्षानीतिमाध्यमेन संस्कृतस्य कश्चित् विशिष्टः विकासः भविष्यति, किन्तु ये खलु इदानीं संस्कृताय संस्कृतरक्षणाय भिन्न भिन्न विद्यालयेषु महाविद्यालयेषु विश्वविद्यालयेषु नियुक्ताः वर्तन्ते। 30-40 वर्षेषु ते किं नवशिक्षानीत्याधारेण तां परम्परां रक्षितुं समर्थाः? मम उत्तरम् अस्ति न। अतः कृपया अस्मिन् विषये मार्गदर्शनं कदाचित् अवश्यं देयं वा यत्र अस्मिन् विषये चिन्तनं जायते। भारतीय ज्ञान परंपरा नवशिक्षा नीतौ किम् अस्ति, का अस्ति, अस्माकीना भारतीय ज्ञान परंपरा का अस्ति इति एतस्य ज्ञानम् आवश्यकं समाजाय। कदाचित् मम अत्र किं नाम भ्रमः भवितुं शक्नोति, कदाचित् पृथक् वार्ताक्रमे स्पष्टतया भवितुं शक्नोति। अस्ति भ्रम एव। यतोहि पूर्वं तु एतद् ध्यातव्यं यत् नवशिक्षानीतिः मया सम्यक्तया द्विवारं सर्वं पठिता अस्ति। राष्ट्रीय शिक्षा नाम एव राष्ट्रीय शिक्षा नीति वर्तते। एतत् तु पूर्वम् अत्र यद्यपि जनाः इदानीमपि जानन्ति यत् कस्तूरीरङ्गन् महोदयः एवं कृतवान्, तर्हि एवं नास्ति। मन्ये 5,000-मिताः जनाः 5,00,00,000-परिमितान् सन्देशान् याचित्वा सर्वेषां सन्देशानाम् उत्तराणि प्रदाय निभाल्य एतत् कार्यं कृतवन्तः सन्ति। अत एव पूर्वम् अस्माकं ज्ञानं केवलं शास्त्रात्मकम् आसीत्, किन्तु इदानीं ज्ञानपरम्परायाः यः क्रमः अत्र उपस्थापितः तस्य जीवने भूमण्डलीकरणमेव मुख्यम् उद्देश्यम्। केवलं सत्यं वदेत् इति शास्त्रे निहितं न स्यात्, वसुधैव कुटुम्बकं केवलं पुस्तके न स्यात्। अत एव ज्ञानपरम्परायाः अत्र किन्तु मुख्यरूपेण एतस्य ऐतिहासिकं तथ्यं ज्ञातव्यमस्ति यत् महत् कार्यं येभिः कृतं, ये अत्र आसन्। वयं तु केवलं एतावदेव जानीमः यत् कस्तूरीरङ्गन् नैव एतत् नास्ति। अहं कदाचित् तं वैयक्तिकं न किमपि ब्रूमः, किन्तु यत् चिन्तनं कदाचित् पृथक्तया तत्र पृथक् रूपेण तस्मिन् विषये चर्चां करिष्यामः। कथं मम तत्र यतोहि अहं केवलं संस्कृतं जानामि, संस्कृतं पश्यामि। यदि तत्र संस्कृतं नास्ति चेत् मम दृष्टिः तत्र न गच्छति, यदि कुत्र कथं भारतीय परंपरा तत्र रक्ष्यते। केवलं परिभाषा माध्यमेन तत्र संस्कृतं योज्यते, योजितं च अस्ति राष्ट्रीय शिक्षा नीतौ। पुनः कदाचित् अस्मिन् विषये चर्चां करिष्यामः। अस्तु, तर्हि इदानीम् एकवारं भवद्भ्यः सर्वेभ्यः समितिपक्षतः अद्य धन्यवादज्ञापनाय इदानीम् अत्र अस्माकं मध्ये उपस्थिताः सन्ति चातुर्वेद संस्कृत प्रचार संस्थान उत्तर प्रदेशस्य महासचिवाः श्रीमन्तः डॉक्टर प्राङ्गेश कुमार मिश्र महोदयाः। ते धन्यवादज्ञापनाय निवेद्यन्ते। धन्यवादज्ञापनेन सह शान्तिभाषणमपि अध्यक्ष महोदयस्य स्वीकृतिम् आदाय समापन घोषणा अपि। जी स्वागतम्। सर्वेभ्यो नमो नमः। आदरणीयाः अस्याः सभायाः प्रतियोगिता सभायाः सभाध्यक्ष चातुर्वेद संस्कृत प्रचार संस्थानस्य उत्तर प्रदेशस्य उपाध्यक्षाः श्रेष्ठाः डॉक्टर अरविंद कुमार तिवारी महाभागाः मुख्यातिथिरूपेण अत्र उपस्थिताः अस्माकं मध्ये उत्तर प्रदेश संस्कृत संस्थानस्य प्रशासनाधिकारिणः संस्कृताः संस्कृतजी डॉक्टर जगदानंद महोदय तथा च अत्र अतिथिरूपेण अस्माकं मध्ये छपरातः डॉक्टर
अन्ये च मित्राणि संस्थानसदस्याः सचिवाः प्रयांसः प्रतिभागिनः मित्राणि महतः प्रमोदस्य अयम् अवसरः यद्वयम् अद्य अस्मिन् पुण्यकाले संस्कृत दिवस महोत्सवे संस्कृत सप्ताहं मन्यमानाः वयम् अद्य संस्कृत सप्ताहे चतुर्थे पंचमे दिवसे अद्य आशुभाषण प्रतियोगिता सम्पादनाय वयमत्र सम्मिलिताः। अत्र अस्माकं स्वल्पमपि निवेदनं स्वीकृत्य अस्माकं मध्ये ये विद्वांसः अतिथयः समुपस्थिताः तान् हार्दं धन्यवादं विज्ञापयामि। तत्र उत्तरप्रदेश संस्कृत संस्थानस्य प्रशासनाधिकारिणः अत्यन्तं व्यस्ताः सन्तोपि स्वकीयं कञ्चित् कालम् अत्र स्वीकृत्य समुपस्थिताः अस्मान् अनुग्रहीतुं छात्रान् च प्रबोधयितुं डॉक्टर अनंत झा महोदयः झटित्येव अस्माकं निवेदनं स्वीकृत्य अस्माकं मध्ये समुपस्थिताः। तेषां महोदयानां कृते हार्दिकं धन्यवादं विज्ञापयामि वितरामि। महोदयाय प्रणामाः अपि मदीयाः प्रणामाः। एवमेव भवतां स्नेहः चातुर्वेद संस्कृत प्रचार संस्थान कार्यकारिणी सदस्येषु भवतां स्नेहः स्यात्। भवतां सहयोगेन भवताम् आशीर्वादैश्च वयमपि सोत्साहं संस्कृतसेवारताः भवेम इति निवेदनं भविष्यति कालेपि यदा भवताम् आवश्यकता भविष्यति तदा भवान् अस्मान् अनुग्रहीष्यन्ति इति मे निवेदनम्। अतः परम् अतिथिरूपेण अस्माकं मध्ये उपस्थिताः निर्णायकत्वं निर्वोढुं छपरातः मित्राणि डॉक्टर अम्बरीश मिश्र महाभागाः महान्तो वैयाकरणाः विद्वांसः एते अपि झटित्येव स्वल्पमपि निवेदनं स्वीकृत्य गुरुतरं दायित्वं निर्वोढुम् अत्र समुपस्थिताः अस्माकं मध्ये। महोदयानां हार्दिकम् अभिनन्दनं हार्दिकं धन्यवादं ज्ञापयामि महोदयाय। एवमेव अस्माकं मध्ये निर्णायकत्वेनैव समुपस्थिताः मऊ जनपदात् राजकीय कन्या महाविद्यालयात् डॉक्टर अविनेन्द्र कुमार पांडे महोदयाः। एते महोदयाः अस्माकं संस्थानस्य सचिवाः अपि वर्तन्ते। एते अपि सर्वदैव संस्कृतसेवायां तत्पराः भवन्ति। अद्यापि अस्माकं निवेदनं स्वीकृत्य गुरुतरं दायित्वं निर्वोढुम् अत्र समुपस्थिताः। तस्मै महोदयाय अपि हार्दिकं धन्यवादं विज्ञापयामि। तथा च अस्माकं मित्राणि डॉक्टर सर्वेश कुमार सांडेल महोदयाः संस्थानसचिवाः एते अपि निर्णायकत्वं निर्वहन्ति। अत्र महोदयाय हार्दिकं धन्यवादं विज्ञापयामि अभिनन्दामि। तथा च अत्र अस्माकम् उत्साहं वर्धितुं ये केपि समुपस्थिताः अस्माकं संस्थानस्य उपाध्यक्षाः प्रोफेसर मंजुलता शर्मा महोदयाः महाभागाः अत्र समुपस्थिताः। महोदयायै हार्दिकं कार्तज्ञं वितरामि धन्यवादं विज्ञापयामि। सर्वदा भवत्याः आशीर्वादाः अस्माकं कृते उपलब्धाः भवन्ति। भवत्यै हार्दिकं धन्यवादं। तथा च अत्र गुरुकुलात् अत्र समुपस्थिताः आचार्य कुशलदेव महाभागाः अस्माकं मध्ये अस्माकम् उत्साहवर्धनार्थं समुपस्थिताः। महोदयाय अपि
हार्दिकं धन्यवादं विज्ञापयामि। तथा च अत्र ये केपि पूर्वमपि संयुक्ताः आसन् विद्वांसः डॉक्टर प्रभात कुमार सिंह महोदयाः, संस्थान सचिवाः, तथा च अन्ये ये केपि विद्वांसः प्रतिभागिनः वा वर्तन्ते, तेषां सर्वेषां प्रतिभागिनां विशेषतः धन्यवादं प्रयामि, यतोहि तेषाम् उपस्थित्या एव अयं कार्यक्रमः सफलतां गच्छति। यतोहि प्रतिभागिनाम् अभावः आशुभाषणप्रतियोगितायां वर्तते। भवताम् उपस्थित्या, यतोहि संख्या तु न्यूना एव आसीत्, किन्तु यः कार्यक्रमः पूर्वं निर्धारितः, सः कार्यक्रमः अवरुद्धो न स्यात् इति धिया भवतां सहयोगेन भवताम् उपस्थित्या अयं कार्यक्रमे सफलतां गतः। अत एव विशेषतया ये केपि प्रतिभागिनः सन्ति तेपि धन्यवादार्हाः, तेषां कृते मम साधुवादाः। तथा च अस्याः सभायाः ये आध्यक्षं निर्वहन्ति अस्माकम् अग्रजाः, तेषां विशेषतः यदि तेषामेव प्रेरणया अद्यतनीयः कार्यक्रमः सञ्जातः। वयं तु निरासङ्गताः पूर्वं, यतोहि संख्या न्यूना आसीत्, कार्यक्रमः भविष्यति, न्यूनतम 10 संख्या स्यात्, किन्तु भवतां प्रेरणया अयं कार्यक्रमः जातः। भवता उक्तं यत् ये केपि सन्ति प्रतिभागिनः, तेषामेव मध्ये प्रतियोगिता स्यात्। अग्रे इयं संख्या वर्धिष्यते इति तेषाम् आशीर्वादः अपि अस्माभिः प्राप्तः। ते महोदयाः धन्यवादार्हाः, तेषां चरणकमलेषु अहं प्रणामाञ्जलिमपि निवेदयामि, धन्यवादाः अपि तेभ्यः वितरामि। तथा च ये केपि प्रत्यक्षरूपेण अस्मिन् कार्यक्रमे सहयोगं प्रदत्तवन्तः, सर्वेभ्यः हार्दिकं धन्यवादं वितीर्य अन्ते शान्तिपाठमपि करोमि। ओम सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांतिः। नगरे नगरे ग्रामे ग्रामे विलसतु संस्कृतवाणी, सदने सदने जन जन वदने जयतु चिरं कल्याणी। सत्यशील सौंदर्य समीरा, ज्ञान जला गति सारा, छल छल कल कल प्रवहतु दिशि दिशि, पावन संस्कृत धारा, पावन संस्कृत धारा। अमरवाणी विजयताम, अमरवाणी विजयताम्। जयतु जय। सर्वेभ्यो नमो नमः। सर्वेभ्यो नमो नमः। श्वः मिलामः। अवश्यं पुनर्मिलामः।